ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 9 श्लोका 3। अमुष्य हि अमुष्य हि अमुष्य हि सरोरुहः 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 अमुष्य हि सरोरुहः अमुष्य हि सरोरुहः अमुष्य हि सरोरुहः किम् अपि किम् अपि किम् अपि किमपि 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 कारणं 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 सम्भवेत् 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 किमपि कारणं सम्भवेत् किमपि कारणं सम्भवेत् किमपि कारणं सम्भवेत् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म इति स्म इति स्म कृतनिश्चयः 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 इति स्म कृतनिश्चयः इति स्म कृतनिश्चयः इति स्म कृतनिश्चयः स खलु स खलु स खलु नालरन्ध्र अध्वना नालरन्ध्र अध्वना नालरन्ध्र अध्वना नालरन्ध्राध्वना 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 स खलु नालरन्ध्राध्वना स खलु नालरन्ध्राध्वना स खलु नालरन्ध्राध्वना इति स्म कृतनिश्चयः इति स्म कृतनिश्चयः इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स खलु नालरन्ध्राध्वना स खलु नालरन्ध्राध्वना इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोग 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 बलविद्यया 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 स्वयोगबलविद्यया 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 समवरूढवान् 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 प्रौढधीः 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 समवरूढवान् प्रौढधीः समवरूढवान् प्रौढधीः समवरूढवान् प्रौढधीः स्वयोगबलविद्यया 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 समवरूढवान् प्रौढधीः समवरूढवान् प्रौढधीः समवरूढवान् प्रौढधीः स्वयोगबलविद्यया समवरूढवान् प्रौढधीः स्वयोगबलविद्यया समवरूढवान् प्रौढधीः स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयं त्वदीयं त्वदीयम् अतिमोहनम् अतिमोहनम् अतिमोहनं त्वदीयमतिमोहनं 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 न तु न तु न तु कलेवरं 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 न तु कलेवरं न तु कलेवरं न तु कलेवरं दृष्टवान् दृष्टवान् दृष्टवान्
न तु कलेवरं दृष्टवान् न तु कलेवरं दृष्टवान् न तु कलेवरं दृष्टवान् त्वदीयमतिमोहनं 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 न तु कलेवरं दृष्टवान् न तु कलेवरं दृष्टवान् न तु कलेवरं दृष्टवान् त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान्।